ॐ शं शनिश्चराय नमः श्रव कृता नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मसृजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नमः पुष्कलगात्राय स्थूलरोम्नेत वै नमः नमो दीर्घाय शुष्काय कालदंष्टनमस्तुते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करे वैदाय च अधोदृष्टे नमस्ते स्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यं व्यम्यनिशिषाय नमोऽस्तु ते तपसाधग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधाताय अतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्ते स्तु कश्यपात्माजसूर् न वे तुष्टो ददासि वैराज्यं हृष्टो हर्षि तत्क्षणात् देवासुरमनुषाश्च सिद्धविद्याधरोरगा त्वया विलोकिता सर्वे नाशं यान्ति समूलता, प्रसाद कुरु मे सौरे वारदो भवभास्करे एवं स्तुतः सदा सौरिर्ग्रहराजो महाबला महावला, प्रसन्नो यदि मे सौरे वरं देहि ममीप्सितं अद्य प्रभृतिलिङ्गाक्ष पीडादेयानकस्य चीत्